नमस्कारः। अयि सुरसरस्वती समाराधनैकव्रतभव्याः सभ्याः केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिवर्यस्य सत्प्रेरणया समायोज्यमानायाम् एतस्यां साक्षात्कारधारायां तत्र भवतां सुरसरस्वती समुपासकानां सर्वेषां हार्दं स्वागतं। मित्राणि, अद्य अस्माकं सौभाग्यवशात् संस्कृतजगति लब्धप्रतिष्ठाः वृन्दारकवन्दनीयाः वरेण्याः आचार्याः प्राक्तनराष्ट्रीयसंस्कृतसंस्थानस्य पूर्वकुलपतयः प्रायः उपद्विशतं संस्कृतग्रन्थानां रचयितारः पुनश्च अस्माकं सर्वेषामपि संस्कृतछात्राणां हृदयेषु गुरुरूपेण येषां संप्रतिष्ठा अस्ति, तादृशाः वरेण्याः आचार्याः आचार्य श्री राधावल्लभ त्रिपाठी महोदयाः अस्माभिः सह संवादार्थं समुपस्थिताः सन्ति। आचार्याः, तत्र भवतां हार्दं स्वागतम्। एतस्मिन् साक्षात्कारे अस्माकं सौभाग्यं यत् भवन्तः अत्र सम्प्राप्ताः सन्ति। महान् प्रमोदः मत्कृतेपि। वस्तुतः संस्कृतछात्राणां कृते प्रेरणा भवतु इति धिया एषः उपक्रमः अस्माभिः क्रियमाणः अस्ति। तत्र आदौ सर्वेषाम् अस्माकं जिज्ञासा अस्ति, भवतां बाल्यकालः कीदृशः आसीत्? काचित् विशिष्टा स्मृतिः, घटना वा यां भवान् अद्यापि स्मरति? बाल्यजीवनविषये वयं ज्ञातुम् इच्छामः। बह्व्यः घटनाः सन्ति, नाना प्रसङ्गाः सन्ति, स्मृतिसागरे तरङ्गिता भवन्ति, नाना स्मृतयः जागृति। बाल्यकालो मम राजगढ़ नगरे व्यतीतः। राजगढ़े एव अहं जनिं लब्धवान्। मध्यप्रदेशस्य मालवक्षेत्रे राजगढ़मण्डलं वर्तते। अत्यन्तमेव रमणीयं नगरं वर्तते। तत्र नेवजनदी प्रवहति। तत्र जनिं लब्ध्वा परस्तात् किञ्चित् कालं यावत् ब्यावरानगरे अध्ययनं कृतं प्रथमकक्षायाम्। अनन्तरं च सुटालिया इति ग्रामः वर्तते समीपमेव। तत्र पितृपादानां नियुक्तिसञ्जाता उच्चतरमाध्यमिकशालायां प्राचार्यत्वेन तत्रापि कानिचित् वर्षाणि व्यतीतानि। प्रायशः बाल्यकालो मम आकेशोर्यात् मालवक्षेत्रे एतेषु नगरेषु अथवा ग्रामे वा व्यतीतः। तत्र जलं प्रति अत्यन्तमेव आकर्षणं मदीये चेतसि आसीदिति अहं मन्ये। बाल्यकालात् प्रवाहः स्वप्नेपि अहं प्रपातान् अवलोकयामि स्म। यत् प्रपाताः सन्ति, पर्वतात् निर्झरिण्यः स्रवन्ति इति वनं वर्तते, वन्यक्षेत्रं वर्तते इति क्वचित् स्वप्ने एतादृशान् स्वप्नान् अहं विलोकयामि स्म। अतएव सर्वथा प्रीतिकर्या या स्मृतयः सन्ति ताः सन्ति। नेवजनद्यां यदि स्नानं कृतं, तरणं तत्रैव मया शिक्षितं। नदी मातृरूपेण प्रतीयते। माता स्वकीये अङ्के धारयति माम् इति भावना तदानीं मदीये अविज्ञातमेव मनसि आसीदिति अहं मन्ये। प्रकृतिं प्रति, निसर्गं प्रति आकर्षणं मदीये चेतसि आबाल्याद् वर्तते। नद्यः, प्रवाहः, पर्वताः, वनानि, एतानि सर्वाणि मदीयं चित्तं, मदीयं मानसम् आकर्षन्ति। अतएव तत्र कानिचित् स्मृतयः तादृश्याः अपि सन्ति या अत्यन्तमेव रोमाञ्चकर्यः भवन्ति। यथा मम माता, यदा वयम् अस्माकं परिवारः ब्यावरानगरे आसीत्, तत्र पितृपादाः अस्माकं विद्यालये प्राचार्याः आसन्। तत्र मम माता प्रतिदिनं वस्त्राणि धावितुं तत्र अजनारनदी प्रवहति, तस्याः घट्टं मम माता वस्त्राणि आदाय गच्छति स्म। अहं तया साकं पृष्ठे गच्छामि स्म। इदानीं नद्यां वस्त्राणि क्षाल्यन्ते। कूपेपि अस्माभिः क्वचित् कूपेपि वस्त्राणि क्षालितानि। यदा वयं छतर्पुरे चतुर्पुरे अस्माकं निवासः आसीत् बुन्देलखण्डक्षेत्रे। तत्र पितृपादा महाविद्यालये प्राध्यापकाः आसन्। तदा
तादृशी जलप्रदाय व्यवस्था नासीत्। कूपे गत्वा स्नानं कूपात् जलम् उद्धृत्य गृहे आनीयं भवति। तत्कृते भृत्याः आसन्, किन्तु प्रायशः एतादृशी व्यवस्था अस्माकं बाल्यकाले आसीत्। नदीभ्योऽपि जलं, पेयं जलं नदीभ्योऽपि आनीयते स्म। नद्यः तदानीं एतादृश्यः पावन्यः आसन्, शुद्धं जलं नदीभ्यो प्राप्यते स्म। कूपेभ्योऽपि जलम् अत्यन्तमेव शुद्धं सुस्वादुजलं प्राप्यते स्म। तत्रैव गत्वा कूपे वस्त्राणि क्षालितानि जलम् उद्धृत्य स्नानं कृतम् इति बाल्यकाले बहुशः कृतं। किन्तु एकदा यदा मम माता अजनारनद्यां ब्यावरा नगरे वस्त्राणां क्षालनाय गता, अहं च पृष्ठे गतवान्, सहसा मम स्खलनं जातं घट्टात्। अहं च प्रवाहे पतिता अहं ब्रुडामि स्म, निमज्जामि स्म। अहं तदानीं तरणं नैव जानामि स्म। प्रायशः मम आयुः तदानीं 3 वर्षीय अहं स्यामिति मन्ये। अहं ब्रुडामि स्म इति अहं स्मरामि। अनन्तरं कथमपि जलमेव स्वयं माम् उद्धरति स्म। एतादृशः अनुभवः भवति यत् जले यदा कश्चन वस्तु पतति तदा उन्मज्जति, तो स्वयमेव अहम् उन्मज्जामि स्म। तो नदी स्वयमेव मां उपरि प्रक्षिपति स्म। प्रक्षेप्य मां प्रवाहे दूरं नैव नीतवती, किन्तु तीरं प्रति नीतवती इति नद्याः एतादृशी प्रवृत्तिः मया तदानीं ज्ञाता। तेन अहं तीरं प्रति स्वतः एव नद्याः एव अहं तत्र क्षिप्तः। अनन्तरं च जानुदग्ने वारि अहम् आत्मानं विलोकयम्। अनन्तरं च स्वयमेव रुदन् अहं तीरं प्राप्तः। मम माता च माम् उद्धृत्य तदानीम् उपावेशयत् इति घटना वर्तते। इयं घटना प्रायशः मम चित्ते स्फुरति यत् कथं नदी स्वयं मां ररक्ष। अहं बालकः तत्र निमज्जामि स्म, सा स्वयं मां क्षिप्तवती, तीरं प्रति क्षिप्तवती। एतादृशः प्रवाहः कदाचित् आसीत्, स्वाभाविकरूपेण एतत् जातं, किन्तु अहं प्रवाहे दूरं नैव गतवान्, तीरं प्रति गतवान्। नद्याः स्वयम् अहं तीरं प्रति प्रेरितः इति एतादृशी घटना अत्यन्तमेव अहं बालकः शिशुः आसम् तदानीं जाता इति एतादृश्यः घटना। एवम् आश्चर्यकरी घटना, शङ्कराचार्याणामपि एतादृशी घटना श्रूयते। संस्कृतछात्राः तत्र भवन्तं स्वस्य आदर्शरूपेण अत्यन्तं श्रद्धया स्मरन्ति। भवतां छात्रजीवनस्य काचित् घटना तादृशी येन ते प्रेरणां प्राप्नुयुः इति किमपि श्रावयन्ति ते? मम छात्रजीवने अध्ययनप्रीता मदीये चरित्रे आबाल्यादेव आसीत्। वृषमहम् अध्ययनशीलः आसम्। अन्ये ये छात्राः मम सहाध्यायिनः आसन् ते परिहासमपि उपहासमपि क्वचित् कुर्वन्ति स्म यदयं सदैव अध्ययनमग्नः भवति। एकदा अहं पितृपादानां यः पुस्तकसङ्ग्रहः आसीत् तस्मात् पुस्तकानि आदाय स्वतः पठामि स्म। तो एकदा अभिज्ञानशाकुन्तलम् अहं पठामि स्म, तस्मात् सङ्ग्रहात् आदाय पुस्तकं। तदानीम् अहं 6ठ कक्षायां स्यां, 12 वर्षीयः कदाचित् मम आयुः स्यात्, अथवा 7म कक्षायाम् अहं स्यां विद्यालये। पितृपादा महाविद्यालयात् आगताः, तैः अवलोकितं यद् अयं शाकुन्तलं पठति। तैः मम मुखं दृष्ट्वा कथितं यत् शाकुन्तलं पठसि इति कथितं। तैः मया किमपि नोत्तरितं। तैः कथितम् अस्तु पठ इति तैः कथितम्। एतद् अहं स्मरामि यतोहि एतादृशम् औदार्यं प्रायशः अस्माकं गुरुजनेषु नैव भवति। कदाचित् एतादृशं बालकं शाकुन्तलम् अधीयानं दृष्ट्वा गुरुजनाः तं तर्जयेयुः यत् त्वत्कृते इदं पुस्तकं नास्ति, अमरकोशं रट अथवा अष्टाध्यायीं लघुसिद्धान्तकौमुदीं पठ। किन्तु मम प्रवृत्तिः तादृशी आसीत्। कादम्बरी विलोकिता सङ्ग्रहे कादम्बरीम् अहं 6ठ कक्षायां यदा अहम् आसं तदा कादम्बरीं पठित्वा किमपि नैव अवगच्छामि, तथापि पठामि। यत् आकर्षणं भवति, यत् अद्भुता वाक्यरचना अत्र वर्तते। एतादृशानि दीर्घाणि वाक्यानि भवन्ति, पृष्ठेषु विततम् एकमेव वाक्यं भवति इति पठितुम् अहं प्रयासं करोमि स्म इति प्रवृत्तिः स्वतः आसीत्। पितृपादैः अहं तथा प्रेरितः यत् तेपि अत्यन्तमेव अध्ययनशीलाः, बहु अध्ययनं ते कुर्वन्ति स्म। तो बाल्यकाले तैः अहं प्रेरितः इति छात्रदशायाम् एतादृश्यः घटना मम मानसे आगच्छन्ति। कैश्चन गुरुभिः अहम् अध्ययनाय प्रेरितः। पुस्तकालये गत्वा बहुकालं तत्र यापयामि स्म इति एतादृशी प्रेरणा पितृपादानां केषाञ्चित् गुरुजनानां च आसीत्। तेषाम् अहं वृषम् अधमर्णोऽस्मि।
अद्य वयं प्रतिष्ठित आचार्यरूपेण भवतां चित्रं पश्यामः। कस्यापि जनस्य व्यक्तित्वनिर्माणे प्रायः एवं दृश्यते, कस्यापि गृहसदस्यस्य पितुर्वा मातुर्वा अन्यस्य कस्यापि वा सदस्यस्य कश्चन प्रभावः भवति। तथा भवतां जीवने कस्य गृहसदस्यस्य तादृशः प्रभावः? मम जीवने तु पितृपादानामेव सर्वङ्कषः प्रभावः वर्तते। मम चरित्रनिर्माणे, विद्याजीवनयात्रायां च तेषामेव सर्वतोमुखम् अवदानं वर्तते इत्यहं मन्ये। ते महाविद्यालये अध्यापयन्ति स्म। आदिवसं महाविद्यालये अध्यापनं विधाय ते यदा गृहम् आगच्छन्ति स्म तदा ते मां मदीयं ज्येष्ठभ्रातरं च उपावेश्य क्वचित् रघुवंशं क्वचित् च अन्यान् संस्कृतग्रन्थान् अध्यापयन्ति स्म। तेषामेव प्रेरणया अस्माभिः आधुनिकशिक्षापद्धत्यापि अधीतं। चतुर्पुरे तेषामेव प्रेरणया, तेषामेव अध्यवसायेन पाठशाला स्थापिता। तस्यां पाठशालायां द्वौ गुरु नियुक्तौ। संस्कृतपरिषत् तैः तत्र स्थापिता। तत्र तैः तेषां प्रेरणया एव अस्माभिः तस्यां पाठशालायामपि प्रवेशः गृहीतः। सायङ्काले सा पाठशाला सञ्चाल्यते स्म। तो विद्यालये आधुनिकपद्धत्या अधीत्य क्वचित् क्रीडासु अपि भागं गृहीत्वा सायङ्काले तस्यां पाठशालायाम् अध्ययनं कृतं। तस्यां पाठशालायां सम्पूर्णानन्दसंस्कृतविश्वविद्यालयस्य पाठ्यक्रमः। तस्याः पाठशालायाः प्रथमा मया उत्तीर्णा, मध्यमा परीक्षायाः अपि पूर्वखण्डः मया उत्तीर्णः। यत् तत्र अधिगतं तद् अत्यन्तमेव सहायकम् आसीत् मम संस्कृतशास्त्राध्ययने, संस्कृताध्ययने। अनन्तरं च मम बोर्ड् परीक्षा उत्तरमध्यमायाः अन्तिमखण्डस्य परीक्षा च युगपद् आगता। तत्र एतादृशी मतिरभवत् यत् एतस्मै प्राथम्यं देयं, या आधुनिकी पद्धतिर्वर्तते, यतोहि अनया दिशा गन्तव्यं मया। अत एव मध्यमा अन्तिमपरीक्षा मया नैव दत्ता। तत्रापि सर्वत्र प्रथमश्रेण्याम् उत्तमाः अङ्काः मया अर्जिताः। विद्यालयेपि प्रथमश्रेण्यां सर्वोत्तमं स्थानम् अहं सर्वत्र सर्वकक्षासु प्राप्तवान्। किन्तु प्राचीनपद्धत्यापि अधीतम्, आधुनिकपद्धत्यापि अधीतं। पितृपादानामपि उभयोः सरण्यो गतिः आसीत्। ते अपि माम् अध्यापयन्ति स्म। तेषां प्रेरणा, तेषां गुरुरूपेण यत् विद्याजीवननिर्माणे अवदानं वर्तते तत् सर्वोपरि वर्तते। तेभ्यो मया बहु लब्धम् इत्येव वक्तुमीहे। प्रथमायां कक्षायामेव यदा अहं विद्यालये आसम् अथवा द्वितीयां कक्षायां यदा अहम् आसं तदा तैः एकदा उक्तं यत् ये विचाराः मनसि आयान्ति ते कर्गदे लेखनीयाः। एतद् वाक्यं तैः उक्तं। तेन मम तादृशी प्रवृत्तिर्जाता यत् किमपि भावना मनसि जागर्ति, ये विचारतरङ्गाः प्रादुर्भवन्ति, ते क्वचित् अहं विलिख्य अभिव्यक्तिपथं नयामि इति एतादृशी प्रवृत्तिः। तेन बहु उपकृतं मम साहित्ययात्रायामपि इति तेषां प्रेरणा तत्र वर्तते। छात्रजीवने भवतां दिनचर्या कीदृशी भवति स्म? अस्माकं छात्राणाम् उपकाराय भवेत्। छात्रजीवने उषसि समुत्थाय स्नानादिकं कृत्वा अध्ययनं करणीयम् इत्येव प्रायशः। प्रातःकाले बहुशः अध्ययनं करोमि स्म। अनन्तरं च विद्यालयं गत्वा तत्र कक्षासु अहम् उपविशामि। पञ्चवादनं यावत्, 10वादनात् प्रायशः 5वादनं यावत् विद्यालये तत्र कक्षासु अध्ययनं भवति। अनन्तरं च क्वचित् क्रीडासु अपि अहं भागं गृह्णामि स्म। क्रिकेट् क्रीडायां, फुट्बाल् क्रीडायामपि क्वचित् अहम् अभ्यासं करोमि स्म। सायङ्काले पाठशालामपि गच्छामि स्म इति एतादृशी दिनचर्या भवति स्म। किन्तु रात्रौ क्वचित् छतर्पुरे यदा वयम् आस्म तदा तत्र जिलापुस्तकालयः आसीत्। तस्मिन् जिलापुस्तकालये गत्वा अहम् अध्ययनं करोमि स्म। तत्र पत्रिकाः बहवः आगच्छन्ति स्म, वृत्तपत्राणि आगच्छन्ति स्म। प्रायशः होरापर्यन्तं तत्र उपविश्य
नानाविधं साहित्यम् अहम् अध्येमि स्म। अनन्तरं च यदा अहं षष्ठकक्षायाम् आसं तदा प्रथमश्रेण्यां प्रथमं स्थानं प्राप्तं, तेन छात्रवृत्तिः प्राप्ता। 10 रूप्यकाणि प्रतिमासं छात्रवृत्तिः लब्धा। 5 रूप्यकेभ्यः तत्र पुस्तकालयस्य सदस्यता प्राप्यते। सदस्यतां प्राप्य पुस्तकानि तत्र प्राप्तुं शक्यन्ते गृहानयनाय। मया 5 रूप्यकाणि दत्त्वा तस्य पुस्तकालयस्य सदस्यता गृहीत्वा तो प्रतिदिवसम् एकं पुस्तकम् आनयामि, पठामि। तो हिन्दीभाषायाः बहवः उपन्यासाः मया यदा अहं षष्ठकक्षायां सप्तमकक्षायाम् आसं तदा महान्तः ये साहित्यकाराः हिन्दीभाषायाः उत्कृष्टाः ये साहित्यकाराः भवन्ति स्म तेषां साहित्यम् अधीतं। बङ्ग्ला उपन्यासानाम् अनुवादाः पठिताः। देवकीनन्दन खत्री इति उपन्यासकारः वर्तते, तत्र तस्य भूतनाथ इति उपन्यासः प्रायशः 8 खण्डेषु भवति। तत्सर्वं पठितं मया षष्ठकक्षायां यदा अहम् आसं। यः पुस्तकालयाध्यक्षः आसीत् सः हसति स्म, यदयं बालकः एतादृशानि पुस्तकानि नयति कस्य कृते नयति। एकदा तेन पृष्टं यत् स्वयमेव अध्येषि, स्वयमेव पठसि अथवा कस्य कृते नयसि। क्वचित् अहं शेक्स्पियरस्य नाटकानि पुस्तकालयात् नयामि स्म। आङ्ग्लभाषया तदानीम् अध्ययनम् आङ्ग्लभाषा तु अस्माकं षष्ठकक्षायाः अध्याप्यते स्म। सप्तमकक्षायाम् अष्टमकक्षायां मया क्वचित् आङ्ग्लसाहित्यम् अधीयते स्म स्वतः प्रेरणया। तो एकदा तेन पृष्टं यत् अस्मिन् पुस्तके किं पठितं निवेदय। तो मया तस्मै स्पष्टीकृतं यत् अस्मिन् पुस्तके इयं कथा वर्तते शेक्स्पियर्स्। तदा असौ सन्तुष्टः जातः यदयं बालकः पुस्तकानि नयति किन्तु स्वयमेव पठति इति। एतादृशी मम प्रवृत्तिः अध्ययनशीलता अत्यन्तमेव तत्र अतितराम् आसीत् तदानीन्तने समये मम। इदानीमपि तथा वर्तते, किन्तु इदानीं तथा निरन्तर्येण पुस्तकानाम् अध्ययनं न भवति। भवतां बाल्यवर्णनेन अस्माभिः ज्ञातं यत् बाल्यकाले एव भवद्भिः साहित्यस्य अध्ययनम् आरब्धम् आसीत्, अपि च लेखनमपि आरब्धम् आसीत्। इदानीं मम प्रश्नः, यदा भवद्भिः संस्कृतं पठनीयम् इति स्वयमेव निश्चयः कृतः आसीत् अथवा आचार्यैः, पुनः इत्युक्ते पितृपादैः, पुनः अन्यः एकः प्रश्नः, कः कविः भवतां बाल्ये मनसि तदानीम् आदर्शरूपेण उपस्थितः आसीत्? मया माध्यमिकशिक्षा यदा अर्जिता, माध्यमिकविद्यालये उच्चतरमाध्यमिकविद्यालये यदा अध्ययनं कृतं तदा तु रसायनशास्त्रं, भौतिकशास्त्रं, गणितं च इति फिजिक्स्, केमिस्ट्रि, मैथमेटिक्स् इति विषयत्रयं मम आसीत्। विज्ञानस्यैव अहं छात्रः आसम्। अनन्तरं च मम प्रथमश्रेण्याम् उच्चतरं स्थानं तत्र आगतं। तस्मिन् विद्यालये एतावद्भिः वर्षैः केनापि छात्रेण एतावन्तः अङ्काः नैव अर्जिताः। मया प्रायशः 87,800 अङ्काः मया अर्जिताः। तस्मिन् समये अङ्काः न भवन्ति, तादृशाः अङ्काः नैव अन्यैः प्राप्यन्ते स्म। मध्यप्रदेश बोर्ड् तत्र बोर्ड् मध्ये अपि मम स्थानम् आसीत्। अत एव सर्वे कथयन्ति स्म यदयम् अभियान्त्रिकी क्षेत्रे गच्छतु अयं बालकः। तस्मिन् समये अभियान्त्रिकी क्षेत्रम् अत्यन्तमेव आकर्षकं भवति स्म। इंजिनियरिङ्ग् महाविद्यालये प्रवेशं गृह्णातु इति सर्वे कथयन्ति स्म। मम पितृपादैः किमपि न कथितं, ते अत्यन्तमेव उदाराः आसन्। तैः कथितं यत् यादृशी प्रवृत्तिर्भवेत् तादृशं करणीयं, स्वयमेव निर्णयः करणीयः। ममैव सहसा एतादृशी रुचिः सञ्जाता। मम अग्रजः अभियान्त्रिकी महाविद्यालये गतवान्। तो मया सहसा अनुभूतं यत् सर्वे ये मेधाविनः सन्ति, येषाम् अङ्काः उच्चतराः भवन्ति, ते सर्वे अभियान्त्रिकी महाविद्यालयेषु गच्छन्ति। तो ये यत् ते करिष्यन्ति तदेव अहं करिष्यामि, तत्र किं वैलक्षण्यं स्यात् इति कृत्वा मया सहसा कथितं यद् अहम् इदानीं कला विषयं गृह्णामि, कलाविषयान् ग्रहीष्यामि। तो महाविद्यालये प्रवेशात् पूर्वम् अहं BSc प्रथमवर्षे प्रवेशं नैव गृहीतवान्। मया BA प्रथमवर्षे प्रवेशः गृहीतः। संस्कृतविषयः, संस्कृतसाहित्यम्, आङ्ग्लसाहित्यं, गणितं च इति विषयत्रयं मया गृहीतं। तो तेन मम जीवनदिक् परिवर्तिता।
अध्ययनदिगपि परिवर्तिता। शनैः शनैः संस्कृते एव अधिकाधिकं मम कार्यं भवेत्, मम रुचिर्भवेत् इति एतादृशी प्रवृत्तिः जागरिता। किन्तु पितृपादानां तत्र आग्रहः नासीत्। यतोहि ये अन्ये तेषां सहयोगिनः आसन् महाविद्यालये, ते सर्वे कथयन्ति यत् संस्कृते अयं बालः न गच्छति, तत्र सेवा न प्राप्येत्, सेवां नैव प्राप्नुयात्, अत एव तादृशः भवताम् आग्रहो न भवेत्। तैरपि अत एव आग्रहः न कृतः। मया कथितं यत् भविष्यति तत् भवेत्, अहं संस्कृतं पठिष्यामि। अनन्तरं च यदा BA परीक्षापरिणामः घोषितः, तत्रापि विश्वविद्यालये मम आसीत् स्थितिः, मेरिट् मध्ये मम स्थानम् आसीत्। तत्र आङ्ग्लभाषायां यदि स्नातकोत्तरकक्षायां प्रवेशः प्राप्यते तर्हि उद्यमप्राप्तौ सौकर्यं स्यात् इति सर्वैः कथितं। महाविद्यालयस्य प्राचार्येणापि माम् आकार्य कथितं यत् आङ्ग्लभाषायां स्नातकोत्तरकक्षायां प्रवेशः ग्राह्यः भवता। मया कथितं यत् अहं संस्कृतमेव इदानीं पठिष्यामि। स्नातकस्तरे आङ्ग्लसाहित्यमपि आसीत्? आङ्ग्लसाहित्यम् आसीत्, संस्कृतसाहित्यम् आसीत्। आङ्ग्लसाहित्ये मम अत्यन्तमेव रुचिरासीत्। आङ्ग्लकविताः वर्षं रोचन्ते स्म। मिल्टन् महाकवेः कविताः सन्तु वा अन्येषां बायरन् कवेः, शैली कवेः, कीट्स् कवेः कविताः सन्तु वा, संस्कृते भवभूतिः अत्यन्तमेव मह्यं रोचते स्म। कालिदासोऽपि वर्षं रोचते स्म। साहित्ये ये श्रेष्ठाः कवयः सन्ति तेषां रचनाः मया अत्यन्तमेव साभिनिवेशं मया अधीयन्ते स्म इति एतादृशी स्थितिः आसीत्। एकं प्रसङ्गं पुनरपि अत्र स्मरामि यद् यदा BA कक्षायाम् अहम् अधीयान् आसम्, तदा महाविद्यालयस्य पत्रिका भवति स्म। तस्यां पत्रिकायां प्रतिवर्षम् अहं लेखं संस्कृतवर्गस्य कृते, आङ्ग्लवर्गस्य कृते अहं ददामि स्म। मम लेखाः तत्र प्रकाश्यन्ते स्म। लेखनं भवतां पूर्वं प्रथमतया संस्कृतभाषायाम् आसीत् अथवा आङ्ग्लभाषायां? आङ्ग्लभाषायां तु प्रथमं नासीत्। किञ्चित् लेखनं हिन्द्यां विहितं मया यदा प्रायशः 9 वर्षदेशीय 10 वर्षदेशीयो वा स्याम्। अनन्तरं च सहैव संस्कृते अपि किञ्चित् अहं लिखामि स्म। किञ्चित् स्वतः एव लिखामि स्म। तत्र किमपि विशिष्टं क्षेत्रं नासीत्। यत्किमपि मनसि आगच्छति, क्वचित् कथां लिखामि, क्वचित् काव्यं तथा न संस्कृते पूर्वं लिखितं, किन्तु गद्ये लिखितं, कथाः लिखिताः। BA कक्षायां यदा अहम् आसं तदा मया कथाः काश्चन लिखिताः। तासु द्वे रचने, कथाद्वयी, तत्र अमृतलता पत्रिका भवति स्म। सात्वलेकर महापण्डिताः तस्याः पत्रिकायाः सम्पादकः। अत्यन्तमेव रुचिकरी रमणीया पत्रिका आसीत्। तस्यां पत्रिकायां द्वे कथे मम प्रकाशिते। मम पितृपादानामपि कविताः तस्यां पत्रिकायां प्रकाश्यन्ते स्म। तो सा पत्रिका गृहम् आगच्छति स्म। तां पत्रिकाम् अवलोक्य मयापि एतदनुभूतं यद् अहमपि रचनां प्रेषयामि। मया रचना प्रेषिता, तैः पण्डितवर्यैः प्रकाशिता इति। संस्कृते BA कक्षायां यदा अहम् आसं तदा लेखनप्रवृत्तिः दृढीयसी जाता, रचनाश्च प्रकाशिताः। हिन्द्यामपि परस्तात् रचनाः मम कथा पत्रिकासु प्रकाशिताः। किन्तु BA कक्षायां यदा अहम् आसं तदा मया एकः लेखः आङ्ग्लभाषायां मिल्टन् एण्ड् भवभूतिः इति लेखः लिखितः। बालबुद्धिः आसीत्। मिल्टनस्य तुलना भवभूतिना सह मया कृता। तत्र यतोहि यादृशी भावुकता, भावोच्छलनं वर्तते भवभूतौ, तादृशं भावोच्छलनं मया मिल्टन् कवौ वर्तते इति किञ्चित् अनुभूतं। तदेव मया लिखित्वा च ये सम्पादकाः आसन् महाविद्यालयपत्रिकायाः तेभ्यः प्रेषितम्। अनन्तरं च एकदा अहं पितृपादानां किञ्चित् पत्रम् आदाय प्राचार्यमहोदयाः ये आसन् तेषां गृहं गतवान्। प्रिन्सिपल्स् बङ्ग्लो यदासीत् तद् भवनं गत्वा एतत् पत्रं प्राचार्याय देयं, तेषां किमपि पत्रमासीत्, तदहम् आदाय प्राचार्याय दातुं गतवान्। प्राचार्यमहोदयाः अत्यन्तमेव कठोरस्वभावाः आसन्। तेषां समक्षं छात्राः कम्पन्ते स्म। तो ते माम् अवलोक्य अत्यन्तमेव कर्कशस्वरेण पृच्छन्ति स्म यद् मिल्टन् एण्ड् भवभूतिः इति यः लेखः आसीत् तत् त्वया लिखितः। मया अत्यन्तमेव भयकम्पितस्वरेण कथितं यत् श्रीमन्मयैव लिखितं। तैः कथितं शोभनः लेखः, अहं प्रसीदामि। एतदपि तैः अत्यन्तमेव कर्कशस्वरेण
परुषस्वरेण कथितं यत् शोभनालेखः अहं तेन प्रसीदामि, मया उक्तं यत् अनुग्रहीतोऽस्मि इति प्रसङ्गं स्मरामि। यद् असौ प्राचार्य आङ्ग्लभाषायाः प्राध्यापकः आसीत्, अत्यन्तमेव विद्वान् आसीत्। PC जोशी इति काशी हिन्दुविश्वविद्यालयात् तेन आङ्ग्लभाषायां स्नातकोत्तरकक्षा उत्तीर्णः, अत्यन्तमेव मेधावी आसीत्। तो तस्य प्रशंसा, यद्यपि अत्यन्तमेव परुषः स्वभावः, अत्यन्तमेव कठोरः अनुशासनप्रियः आसीत्, किन्तु तेन प्रशंसा कृता इति अत्यन्तमेव मत्कृते प्रीतिकरी घटना वर्तते। मम लेखः तेन प्रशंसितः आङ्ग्लभाषाविदुषा इति एतादृशाः प्रसङ्गाः तदानीं BA कक्षायां यदा अहम् आसं तस्य कालस्य केचन सन्ति। प्रथमं प्रकाशनं यदा भवति तदानीं कस्यापि लेखकस्य महान् आनन्दः भवति। सः अवसरः कदा बाल्ये एव काले भवद्भिः प्राप्तः? प्रायः बाल्यकाले तु न, किशोरावस्थायां यदा BA प्रथमवर्षे द्वितीयवर्षे अहम् आसं तदा पत्रिकायां रचनाः प्रकाशिता, पत्रिका च आगता, उत्कटं प्रतीक्षा भवति यत् रचना प्रेषिता, स्वीकृतिर्लभ्यते वा न वा, प्रकाशिता भवति वा न वा। किन्तु डाकद्वारेण यदा पत्रिका आगच्छति, उद्घाट्य पश्यामि तदा आनन्दः भवति, महान् परितोषः भवति, इति रोमाञ्चः भवति। इति तु लेखकस्य कृते इयं या इच्छा भवति, यशोलिप्सा भवति। सर्वेषु जनेषु रचनाकारेषु अपि यशोलिप्सा भवति। ये अत्यन्तमेव उदात्तचरित्राः जनाः भवन्ति तेषु अपि यशस्तु रक्षं यशोधनैः इति कालिदासेनापि उक्तम्। अत एव इयं दुर्बलता भवति मुक्तपुरुषाणामपि उदात्तपुरुषाणामपि, यद् यशस्तु रक्षं यशोलिप्सापि भवति। तो किञ्चित् प्रकाशनेच्छा भवति यत् अस्माकं रचना प्रकाश्येरन्, अस्माकं रचना प्रकाशिता भवन्तु इति एतादृशी इच्छा भवति। शिश्रक्षापि भवति, रचनायाः इच्छाया भवति, सा शिश्रक्षा भवति, सापि भवति, किन्तु प्रकाशितानि भवन्ति, अस्माकं रचना प्रकाशिता भवेयुः, इयमपि स्वाभाविकी इच्छा भवति। तेन यदि प्रशंसा प्राप्यते सापि अस्माकं कृते प्रीतिकरी वार्ता भवति इति प्रायः किशोरावस्थायां रचनायाः प्रकाशिताः, ताः प्रकाशिताः दृष्ट्वा प्रमोदः मया लभ्यते स्म इति अहं स्मरामि। कश्चित् एकः शिक्षकः विशेषतया स्मर्यते छात्रैः, यस्य अधिकः प्रभावः भवति, तादृशं कमपि भवतः शिक्षकं भवान् स्मरति वा? तादृशाः केचन शिक्षकाः सन्ति। प्रथमं तु मम पितृपादाः एव, यतोहि तेषाम् अध्यापनशैली अपि अत्यन्तमेव रुचिकरी भवति स्म। नानाप्रसङ्गान् ते मध्ये मध्ये आनयन्ति स्म, कथा आनयन्ति स्म, विस्तरेण व्याख्यां कुर्वन्ति स्म। ते प्रथमे गुरवः ते आसन् मम। अनन्तरं च केषाञ्चित् दिनानि मया आचार्यप्रभुरेभ्यः रेवाप्रसादद्विवेदिभ्यः अध्ययनं विहितं। ते अत्यन्तमेव महनीयाः गुरवः सन्ति। साहित्यशास्त्रं यद् अधीतं बहुकालं यावत् न अधीतम्। इयं तु अत्यन्तमेव किञ्चित् दुर्भाग्यकरमपि मत्कृते आसीत्। तेषां नियुक्तिः सागरविश्वविद्यालये प्रवाचकपदे सञ्जाता। तदानीमेव काले तेषां नियुक्तिपत्रं काशी हिन्दुविश्वविद्यालयस्य कृते आगतम्। अस्माकं ये गुरवः आसन् ते अत्यन्तमेव स्नेह्यन्ति स्म। आचार्यवर्येषु, रेवाप्रसादद्विवेदिवर्येषु तेषां महान् स्नेहः आसीत्। ते काशीं गच्छन्ति स्म। ततः प्राग् अस्माकं ये छात्राः सन्ति MA कक्षासु, तान् भवान् अध्यापयतु आगत्य इति अस्माकं गुरुपादै रामजी उपाध्यायवर्यैः ते अनुरुद्धाः। अत एव प्रायशः सप्ताहावधये ते आगताः सागरं। रसगङ्गाधरं पाठयितुं कोऽपि तत्र योग्य अध्यापकः समर्थः नासीत् अस्माकं विभागे इति एतादृशी स्थितिः आसीत्। अत एव रेवाप्रसादद्विवेदिवर्यः अस्माकं गुरुपादैः आहूताः। तैश्च प्रायशः 6 दिनानि तत्र स्थित्वा प्रथमाननः रसगङ्गाधरस्य अध्यापितः। प्रायशः 6 होरापर्यन्तम् प्रातःकालात् सायं यावत् ते अध्यापयन्ति स्म। समग्रोऽपि प्रथमाननः तैः एवम् अध्यापितः। यत्किमपि साहित्यशास्त्रस्य अध्ययनं सप्ताहावधिकाले तस्मिन् मया लब्धं, तद् अत्यन्तमेव उपकारकं मत्कृते आसीत्। अत एव ते पितृपादानाम् अनन्तरं ते अत्यन्तमेव आदरास्पदं मम गुरवः सन्ति। आचार्यवर्याः रेवाप्रसादद्विवेदिनः, तेषाम् अध्यापनशैली कथं जटिलाः, ग्रन्थयः कथम् उद्भेदनीयाः इति तेषाम् एतादृशी यद् लक्षणत्रयं वर्तते रसगङ्गाधरे, रमणीयार्थप्रतिपादक
शब्दः काव्यं रमणीयता च लोकोत्तराह्लादजनज्ञानगोचरता लोकोत्तरत्वं च चमत्कारत्वापरपर्यायः ज्ञानविशेषः इति एतादृशानि वाक्यानि तेषां यत् नव्यन्याय संवलिता या वाक्यावली वर्तते सा कथम् उन्मोच्यते स्मृतैः, कथम् उन्मील्यते स्मृतैः इति मया तत्र दृष्टम्। अत्यन्तमेव स्पष्टं वर्तते, तेषाम् अवधातम् अध्ययनम् आसीत्, तेन मम बहु उपकृतम्। अनन्तरं च विश्वनाथभट्टाचार्यवर्याः आसन्, ते साहित्यशास्त्रे अनन्तरं यत्किमपि प्राप्तम्, एतदपि दुर्भाग्यं मम अभवत् यत् एम ए पूर्वार्धकक्षायामेव केवलं काव्यप्रकाशः तेषां मुखारविन्दात् मया श्रुतः अधीतः, तेभ्यः अधीतं मया काव्यप्रकाशस्य अध्ययनं कृतम्। अनन्तरं यदा अहम् उत्तरार्धे प्रवेशं प्राप्तवान् तदा तेषामपि नियुक्तिः काशीहिन्दुविश्वविद्यालये सञ्जाता इति। अत एव प्रायः स्वाध्यायेन बहु अधीतं, पुस्तकालयेषु स्थित्वा टीकाः पठित्वा बहु अध्ययनं कृतं, किन्तु केचन गुरवः अत्यन्तमेव सुयोग्याः प्राप्ताः। रामजी उपाध्यायवर्याः तेषां प्राकृतभाषायां पालिभाषायां भारतीयसंस्कृतौ च अनितरसाधारणी गतिः आसीत्, ते अस्माकम् अत्यन्तमेव महनीयाः आदरास्पदं गुरवः सन्ति इति केचन गुरवः सन्ति। बहूनां गुरूणां मम विद्याजीवननिर्माणे अवदानं वर्तते। अभिनवगुप्तपादः तत्र अभिप्रैति यद् एकस्यैव गुरोः सकाशे अध्ययनम् अलं क्वचित् न भवेत्, अतः एव बहुभ्यो गुरुभ्यो अध्ययनं करणीयं। यथा कश्चन भ्रमरः एकस्मादेव पुष्पात् रसं नैव गृह्णाति, प्रतिपुष्पं गत्वा रसं गृह्णाति, तथैव ये महनीयाः गुरवः भवेयुः तेभ्यः ज्ञानार्जनं करणीयम् इति आचार्यपादाः अभिनवगुप्तवर्याः आमनन्ति। ममापि एतादृशः अनुभवः भवति यत् एकः गुरुः पर्याप्तः क्वचित् न भवेत्, यतोहि विशिष्टं क्षेत्रं गुरुविशेषस्य विशिष्टं क्षेत्रं भवति। मम च एकस्यामेव दिशायाम् अध्ययनप्रवृत्तिर्नाभूत्, बहुषु दिक्षु मम प्रवृत्तिरभवत्, अत एव नानागुरुभ्यः किञ्चित् यद् अधीतं तत् सहायकम् अभवत् मत्कृते इत्येव वक्तुं शक्नोमि। नैकं शास्त्रम् अधीयानो गच्छति शास्त्रनिर्णयम् इति उक्तिः वस्तुतः चरितार्थः जाता। भवद्भिः विविधानि शास्त्राणि पठितानि, विविधगुरुभ्यः अध्ययनं कृतं, पुनः यदा स्वयं भवन्तः शिक्षकरूपेण सागरविश्वविद्यालये अथवा अन्य संस्थासु पाठितवन्तः, इदानीं यथा भवतां गुरुपरम्परा अतीव समृद्धा अस्ति तथैव शिष्यपरम्परा अपि अतीव समृद्धा अस्ति। इदानीं भवतां शिष्येषु इदानीं केषाञ्चन नामानि अथवा तेषां कार्यविषये किञ्चित् वदन्ति तर्हि अस्माकं कृते प्रेरणास्पदं भवेत्।